लोकवीरं महापूज्यं सर्वरक्षाकरं पार्वती पार्वतीहृदयानन्दं शास्तारं प्रणमाम्यहम् स्वामी विप्रपूज्यं विश्ववन्द्यं विष्णुशम्भो प्रियं सुतम् क्षिप्रसादनिरतं शास्तारम् प्रणवाम्यहम् स्वामये मत्तमातङ्गगमनं कारुण्यामृतपूरितम् सर्वविघ्रहरम् देवम् शास्तारम् प्रणमाम्यहम् स्वामिये प्पा अस्मत्कुलेश्वरम् देवम् अस्मत् शत्रुविनाशनम् अस्मदिष्टप्रदाधारम् शास्त्रारम् प्रणमाम्यहम् शरणमय्यप्पा शरणमय्यप्पाण्डेशवंशतिलकम् केरले केलि विग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम् स्वामिये शरणमय्य पञ्चरत्नाक्य मे तद्यो नित्यः शुद्धः पठेन्न तस्य प्रसन्नो भगवान् शास्ता वसति मानसे स्वामये शरणमय्यप्पात्रियम्बकपुराशं गणाधिपसमन्वितं गजारूढमहं वनुदे शास्तारं पुनदैव